शोभनम द्वितीयं वाक्यं द्वितीयं हाँ नैमेषः अहं दण्डदीपेन ताडयामि ओ दण्डदीपः दण्डः अहं दण्डः ताडयामि हस्तः हस्तेन हस्तः हस्तेन दण्डः दण्डेन दण्डेन मयूरी अहं दण्डेन ताडयामि दण्डेन ताडयामि अस्तु हस्तः हस्तेन दण्डः दण्डेन मुखं मुखेन मुखं मुखेन हां मुखेन किंजल अहं मुखेन वदामि मुखेन वदामि शोभनम् अस्तु किंजल मुखेन वदति अहम् मुखेन वदामि शिक्षकः मुखेन वदति अर्जुनः मुखेन वदति परन्तु किं वदति श्लोकं वदति मन्त्रं वदति वाक्यं वदति किं वदति अहम् मुखेन श्लोकं वदामि उत्तमम् उत्तमम् शोभनम् द्वितीयं भूमि अहम् प्रार्थना वदति प्रार्थनां वदामि पुनः अहम् अहम् प्रार्थना अहम् मुखेन मुखेन वदामि वदामि शोभनम् अस्तु अग्रे किं किं वदति मुखेन किं किं वदति हाँ मुखेन विलास अहम् मुखेन गीतं गायामि गीतं गायामि शोभनम् जीनल अहम् मुखेन कविता गायामि कवितां गायामि अरविंद अहम् मुखेन मुखेन श्लोकं गायामि श्लोकं गायामि अस्तु शोभनम् मुखं मुखेन मुखं मुखेन पुष्पं पुष्पेन वस्त्रं वस्त्रेण जलं जलेन जलेन जलं जलेन जलेन किं करोति स्नानं पूर्णं वाक्यं संपूर्णं वाक्यं हाँ अल्पा जलेन अहम् जलेन स्नानं करोमि उत्तमं पायल अहम् जलेन स्नानं करोमि उत्तमं जलेन स्नानं करोमि अस्तु फेनकं किम् फेनकं स्नानफेनकं किं फेनकम् अहम् स्नानफेनकेन स्नानं करोमि फेनकेन स्नानं करोमि भवतः नाम मेहुलः मेहुलः लैफ् बाय् फेनकेन स्नानं करोति केन फेनकेन लैफ् बाय् फेनकेन किशनः केन फेनकेन स्नानं करोति ओ किशनः डेटोल् फेनकेन स्नानं करोति फेनकं फेनकेन वस्त्रं वस्त्रेण फलं फलेन फलेन अस्तु अहम् संख्यां पाठयामि संख्या अर्थात् एकं द्वे त्रीणि चत्वारि एकवारं अहं पाठयामि सर्वे पठन्तु सर्वे वदन्तु एकं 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 द्वे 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 त्रीणि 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 चत्वारि चत्वारि पञ्च पञ्च षट् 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 सप्त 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 अष्ट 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 नव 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 दश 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 एकादश एकादश द्वादश द्वादश त्रयोदश त्रयोदश
चतुर्दश चतुर्दश पञ्चदश पञ्चदश षोडश षोडश सप्तदश सप्तदश अष्टादश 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 नवदश नवदश विंशतिः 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 एकविंशतिः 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 द्वाविंशतिः द्वाविंशतिः दश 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 विंशतिः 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 त्रिंशत् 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 चत्वारिंशत् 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 पञ्चाशत् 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 पुनः दश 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 विंशतिः विंशतिः त्रिंशत् त्रिंशत् चत्वारिंशत् चत्वारिंशत् पञ्चाशत् पञ्चाशत् एकां क्रीडां क्रीडामः हा क्रीडा क्रीडा अर्थात् रमत् है ना एषः एकः गणः एषः द्वितीयः गणः एकः गणः द्वितीयः गणः एकः बालकः आगच्छति अथवा छात्रः एकः आगच्छति इतः अपि एकः छात्रः आगच्छति स्पर्धा संख्या स्पर्धा हा आगच्छतु एकः जनः किशनः अत्र विलास अहम् एकां संख्यां वदामि अहम् एकां संख्यां वदामि शीघ्रं लेखनम् किम् शीघ्रं लेखनम् हाँ यस्य गणस्य छात्रः प्रथमं लिखति तस्य गणस्य विजयः एकः गुणः द्वितीयः गुणः तृतीयः गुणः यस्य गणस्य त्रयः गुणः तस्य गणस्य विजयः किम् विजयः अस्तु तैयार सिद्धः किञ्चित् दूरं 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 हा अस्तु अहं वदामि अष्टचत्वारिंशत् ओ शोभनं बालिका प्रथमं लिखितवती अष्टचत्वारिंशत् इट्ले हा अस्तु अष्टचत्वारिंशत् तो एषः गणः शिवाजीगणः एषः कः गणः शिवाजीगणः एषः महाराणा प्रताप गणः कः गणः महाराणा प्रताप तो शिवाजीगणस्य एकः गुणः महाराणा प्रतापस्य मोदकम् किम् मोदकम् महाराणा प्रताप गणस्य मोदकम् हा अस्तु शीघ्रं द्वितीयः जनः द्वितीयः शीघ्रं शीघ्रं अत्र न न हा अरविन्द अत्र शिवाजीगणस्य कुलदीपः झटिति वेगेन वदामि पञ्चाशीतिः पञ्चाशीतिः ओ अरविन्दः शुद्धं लिखति महाराणाप्रतापगणस्य एकः गुणः अस्तु अत्र एकम् अत्र मोदकम् अग्रे शीघ्रं ध्रुवः तत्र उन्नति अत्र पेटिकायां सुधाखण्डः अस्ति लिखतु षड्त्रिंशत् ओहो उन्नति शीघ्रं लिखितवती षड्त्रिंशत् षड्त्रिंशत् एट्ले शोभनम् अत्र एकः गुणः अत्र मोदकम् तत्र शिवाजीगणस्य विजयार्थम् एकः गुणः आवश्यकः अत्र विजयार्थं द्वे चल शीघ्रं हा जीनल् अत्र
झटिति लिखतु चतुष्पञ्चाशत् कः गणः विजयं प्राप्नोति कः गणः महाराणाप्रताप गणः शोभनम् अत्र एकम् अत्र ओ विजयार्थम् अन्तिमः गुणः महाराणाप्रतापस्य अपि शिवाजी महाराजस्य अपि अन्तिमः गुणः शीघ्रम् हा तत्र अस्ति अन्तिमः गुणः तयार् सिद्धः अस्तु लिखतु अष्टाविंशतिः अष्टाविंशतिः समाजसेवा न अष्टाविंशतिः अत्र कोऽपि जानाति अष्टाविंशतिः हा शीघ्रं शीघ्रम् आगच्छतु शीघ्रं शीघ्रं अष्टाविंशतिः ओ शिवाजीमहाराजस्य गणस्य विजयः एषा सङ्ख्याक्रीडा अन्ते एकां कथां वदामि ध्यानपूर्वकं शृण्वन्तु अहं प्रश्नम् अपि पृच्छामि अन्तिमे एकः ग्रामः अस्ति ग्रामस्य समीपे एकं विशालं वनम् अस्ति किमस्ति विशालं वनं ग्रामः ग्रामस्य समीपे वनं वनस्य समीपे एकं नगरम् अस्ति किमस्ति अस्तु ग्रामे किमपि वस्तु न मिलति तद् वस्तु कुत्र मिलति कुत्र मिलति तो ग्रामजनः कुत्र गच्छति नगरं परन्तु नगरगमनसमये मार्गे किम् अस्ति वनम् अस्ति किम् अस्ति सर्वे ग्रामजनाः भयं कुर्वन्ति मार्गे वनम् अस्ति वने व्याघ्रः नास्ति सिंहः नास्ति गजः नास्ति ले वने व्याघ्रः नास्ति सिंहः नास्ति गजः नास्ति कः अस्ति वने एकः राक्षसः अस्ति राक्षसः एवं मस्तके शृङ्गं दन्तः भयङ्करः राक्षसः राक्षसः कुत्र निवसति वने कुत्र निवसति वने ग्रामजनः पदयात्रां करोति नगरं गच्छति मार्गे राक्षसः मिलति राम राम वदति राम राम वदति किं करोति खादति किं करोति समाप्तं तो सर्वे ग्रामजनाः भयभीताः एकः अपि ग्रामजनः नगरं न गच्छति नगरं न गच्छति परन्तु तत्र ग्रामे एकः लघु बालकः यथा अरुणः अस्ति तथैव लघु बालकः बहु बुद्धिमान् बालकस्य नाम चतुरः किं नाम चतुरः बहु बुद्धिमान् बालकः बालकः ग्रामस्य प्रमुखसमीपं गच्छति नाम्ना सर्पञ्च होय ने ग्रामस्य प्रमुखः प्रमुखस्य समीपं गच्छति ओ पशाकाका चिन्तां न करोतु अहं वनं गच्छामि कुत्र गच्छामि अहं वनं गच्छामि राक्षसं मारयामि तो पशाकाका हास्यं करोति भवान् लघु बालकः राक्षसं मारयति गच्छतु गच्छतु गृहं गच्छतु शयनं करोतु बालकः बहु निराशः बहु खिन्नः जातः गृहं गच्छति शयनं करोति परन्तु बालकः प्रातःकाले चतुर्वादने उत्तिष्ठति कदा उत्तिष्ठति चतुर्वादने उत्तिष्ठति पदयात्रां करोति किं करोति पदयात्रां करोति वनं गच्छति वने कः निवसति राक्षसः
राक्षसः बालकः पदयात्रां करोति षड्वादने वने प्रविशति कस्मिन् समये षड्वादने राक्षसः निद्रामग्नः राक्षसस्य निवासस्थानं कुटीरम् अस्ति शक्यते कुटीरं नास्ति राक्षसस्य निवासस्थानं मन्दिरम् अस्ति राक्षसस्य निवासस्थानं गृहम् अस्ति राक्षसः गुहायां निवसति कुत्र निवसति गुहायां गुहा इत्ले गुफा राक्षसः निद्रामग्नः निद्रां करोति बालकः बहुबुद्धिमान् गुहा सम्मुखे गुफानि सामे हैं एकः पर्वतः अस्ति किम् अस्ति पर्वतः बालकः उपरि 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 आरोहणं करोति किम् करोति आरोहणं उपरि गच्छति पश्चात् उच्चैः वदति रे ओ राक्षस आगच्छतु आगच्छतु बहिरागच्छतु सः राक्षसः निद्रामग्नः बालकः वारं वारं वदति अरे राक्षसः बहिरागच्छतु बहिरागच्छतु सः राक्षसः निद्रामग्नः वारं वारं शृणोति राक्षसः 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 उत्तिष्ठति कोपायमानः भयंकरः कोपः उत्तिष्ठति कोपं करोति दं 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 बहिः आगच्छति कुत्र आगच्छति बहिः आगच्छति सर्वत्र पश्यति अरे एकः अपि जनः नास्ति मम आह्वानं करोति कस्य कः कः बलवान् अस्ति मम आह्वानं करोति अत्र नास्ति अरे कः अस्ति कुत्र अस्ति बालकः कुत्र अस्ति उपरि कुत्र अस्ति कस्य उपरि पर्वतस्य उपरि बालकः वदति रे ए राक्षस अत्र पश्यतु उपरि उपरि राक्षसः उपरि पश्यति ए कः अस्ति लघु बालकः ए बालक अरे ओ टेणिया भवान् मम आह्वानं करोति भवतः मृत्युः आगतः हा बालकः वदति भवतः मृत्युः आगतः मम न अहं यमराजस्य अवतारः अस्मि कस्य अवतारः राक्षसः अट्टहास्यं कर भवान् यमराजः हा अहं यमराजः भवन्तं मारयामि किं करोमि